अस्मिन् पर्याये अस्माकं सेल्फ लर्निंग क्वेश्चन बालानां कृते चिन्तितम् अत्यन्तं सुन्दरतया आगतं भोः। भवतु इदानीं पश्यामि कः समयः। अद्यापि एषा मम पत्नी सर्वाणि कार्याणि विलम्बेन करोति। मम गमनसमयः सञ्जातः। अयि कुत्र अस्ति आगच्छतु। सर्वदा भवती प्रतिदिनं विलम्बेन कार्याणि करोति, तेन मम कार्यहानिः जायते। आगच्छतु। किं कार्यं कृतवती एतावत्पर्यन्तं भवती? अहं विलम्बं कृतवती वा? पश्यतु कः समयः। 5:00 अहं पूजादिकं समापितवती, चायपानं सिद्धं कृतवती, अल्पाहारः सिद्धः अस्ति। तर्हि समयः कः इति वदति भवती? 5:00। 5:00 वा? आगच्छतु आगच्छतु, समयं दर्शयामि। 8:10 8:08 जायते। 5:00 तत्र घटी स्थगिता। एवं भवती मायां कृतवती। साधयतु।